श्रीशैलपुत्री स्तोत्रम् ध्यानम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। शैलपुत्र्यै नमः ध्यानं समर्पयामि। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि
भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं
शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्।
चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान्
सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वं हि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्
त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् प्रथम दुर्गा त्वमहि भवसागरहतारिणीं धन ऐश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वमहि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वमहि महामोहविनाशिनी भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् इति श्री शैलपुत्री स्तोत्रम्। श्री शैलपुत्र्यै नमः।